नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। इयमत्र आर्य। आदौ प्रमुखाः वार्ताः। ന്യൂസ് ഹെഡ്ലൈൻസ് brought to you by സാനിറ്ററി ആൻഡ് ബാത്റൂം ഫർണിച്ചറുകൾക്ക് കേരളം ഇന്ന് വരെ കണ്ടതിൽ വെച്ച് ഏറ്റവും കിടിലൻ ഓഫറുകൾ. കിനോ ബസാർ. ईडी आक्रमण अभियोगस्य पादकीभ्यः पूर्वमपि रक्षकाणां प्रतिमिति। अन्वेषण उद्योगस्थस्य पुरतः हस्ताक्षरं करणीयमिति न्यायालयविधि लङ्घयत्। रक्षकालय सम्मुखे लघुदृश्यानां चित्रीकरणं निरन्तरं प्रचलति। निर्णायकदृश्यानि जनं दृश्यवाहिनी प्रकाशयति। खलिस्तानीनाम् उद्गूर्णता आक्रमणप्रयत्नं भञ्जयत् सुरक्षासेना। त्रयः पञ्जाब स्वदेशिनः निबद्धाः अभवन्। आयुधानि AED शस्त्राणि अधीतानि जातानि। देवस्वमन्दिराणाम् आस्तिमूल्यं रेखयितुं सर्वकारः सुवर्णरजतानीनां मूल्यवस्तूनां गणना साङ्केतिकलेखनं करिष्यति। 30,000 एकर् देवस्वं भूमि अन्याधीनं जातवर्तांशाः संरक्षणमकरोत् जनं दृश्यवाहिनी। इरानं विरुद्धम् आर्थिक उपरोधनयाः शीघ्रम् आरम्भं भविष्यति इति अमेरिकायाः कोषाध्यक्षः स्कॉट् बेसेण्ट्। इरानम् अन्यराष्ट्रेभ्यः प्राप्नुवन् आर्थिक अवष्टम्भानां विच्छेदनं लक्षयिष्यति इति अयं समूहमाध्यमे अलिखत्। होर्मुस् मार्गं सञ्चरन् नावाभ्यः शुल्कं विधातुम् इरान् संसत् अङ्गीकारोत् परं भवति अमेरिकीयप्रक्रमः। इरानम् आर्थिकसाहाय्यं दत्तराष्ट्रान् विरुद्धम् उपरोधाय आवलि प्रदास्यति इति अमेरिका पूर्वम् असूचयत्। आर्थिकरीत्या इरानं पूर्णतया दुर्बलं करिष्यति इति अमेरिकायाः राष्ट्रपतिः प्रास्तौत्। अस्मिन् साहचर्ये अस्ति आर्थिकप्रक्रमाय अद्य एव आरम्भं भविष्यति इति अमेरिकायाः कोषाध्यक्षः स्कॉट् बेसेण्ट् अवदत्। इरानं प्रति आर्थिकसमर्थनस्य पूर्णविच्छेदमस्ति अमेरिकायाः लक्ष्यमिति सः अवदत्। किमपि कर्तुं शक्तः इति इरानस्य धारणा डोनाल्ड् ट्रम्पस्य प्रशासनकाले असाध्यमित्यपि सः सामाजिकमाध्यमद्वारा व्यक्त्यकरोत्। होर्मुस् नौपतनात् गच्छन्तीनां नावायै शुल्कं दापयितुं ह्यः इरानस्य संसत्सभा अङ्गीकारमतात्। पश्चादासीत् अमेरिकायाः ट्रेषरी सचिवस्य पक्षात् अन्तिमवित्तीयपदं प्रति प्रक्रमः भविष्यति इति चेतावनीम् आगताः। वार्तादलं जनम्। धर्मपरिवर्तनं विरुध्य प्रवृत्तजाग्रता प्रयत्नानां हेतुना प्राणाहुतिं कृतः वेदान्तकेसरी स्वामी लक्ष्मणानन्दसरस्वतीना जन्मशताब्दी आघोषाय प्रारम्भः। ओडिशायां 25,000 स्थलेषु जन्मशताब्दी कार्यक्रमाः संघाटयन्ति। हिन्दु स्वाभिमानं समुद्घोषयन् कार्यक्रमाणाम् आयोजनं प्रचलति। स्वामी लक्ष्मणानन्द सरस्वती जन्मशताब्दी आघोषसमित्याः नेतृत्वे आघोषक्रमाः संघाटयन्ति। कलशघोषयात्रा, गोपूजा, यज्ञं, नगरप्रदक्षिणं, धार्मिकसम्मेलनं, सांस्कृतिककार्यक्रमाः, प्रभाषणानि, स्वामिनः आदर्शम् आधारितं प्रदर्शनं च आघोषस्य अङ्गतया संघाटयति। मुख्यमंत्री मोहन चरण मांझी, स्वामी ब्रह्मानंद सरस्वती, स्वामी सच्चिदानंद, शिवदास बाबा, स्मृति सागर महाराज, जीवन चैतन्य महाराज, सच्चिदानंद दास महाराज, बाबा विश्वनाथ दास, शारदानंद सरस्वती, अविनाश बाबा, RSS क्षेत्र कार्यवाह दुर्गा प्रसाद साहू प्रभृतयः विविध प्रदेशेषु प्रचलन् आघोषेषु भागभाजः भवन्ति। सेप्टेम्बर् 4 दिनाङ्कपर्यन्तम् ओडिशायाः ग्रामेषु लक्ष्मणानन्द सरस्वती स्मृतिसमाचरणक्रमाः आचरन्ति। अक्टोबर् मासे चकापादे संस्कृतसम्मेलनं, जलेस्पदायां वनितासम्मेलनं च आयोजयताम्। नवम्बर् मासे सम्बल्पुर, ब्रह्मपुर, भुवनेश्वर, हरिद्वार, देहली, मुम्बै, बेङ्गलूरु, हैदराबाद, कोल्कत्ता केन्द्रेषु महासम्मेलनानि भविष्यन्ति। 27,200 वर्षे जनवरी मासात् एप्रिल् पर्यन्तं ग्रामेषु सन्यासीप्रवराणां नेतृत्वे जागरणयात्राः, मे मासे नगरेषु विशालहिन्दुसम्मेलनानि च संघाटयिष्यन्ति। धर्मपरिवर्तन, मावोയിസ്റ്റ് उग्रवादिनां प्रयत्नानि विरुध्य समाजे जागृताविधानाय नेतृत्वं प्रदत्तः स्वामी लक्ष्मणानन्द। प्रयत्नोऽयम् अस्य निहनाय हेतुरजायत। वनवासी समाजस्य धर्मपरिवर्तनं विरुध्य लक्ष्मणानन्द सरस्वतिना कृतं संघर्षं निस्सीमं वर्तते। अतः एव
लक्ष्मणानन्दसरस्वतिनः जन्मशताब्दी आघोषैः हैन्दवजागरणाय ऊर्जप्रदानमेव लक्ष्ययति. वार्तादलं जनम्. ദേശീയ സുരക്ഷാ ഉപദേഷ്टा अजित डोवल बीजिंग प्राप्तवान्. चैनीस् विदेशकार्यमन्त्री वाङ्ग् यी मेलनं करिष्यति. सीमा सम्बन्धी विषयाः परिचर्चयिष्यति. सीमोल्लङ्घित उद्गूर्णता सम्बन्धी विषये भारतस्य आशङ्का चैनीस् विदेशकार्यमन्त्रिणा भविष्यमाण चर्चायाम् अजित डोवल उन्नायति स्यात्. सेप्टेम्बर् 12-13 दिनाङ्कयोः भविष्यमाण ब्रिक्स् सम्मेलने भागग्रहणाय चैनीस् प्रेसिडेण्ट् शी जिन्पिङ्ग् भारतं सन्दर्शयति. चीना राष्ट्रपतेः सन्दर्शनात् पूर्वतननिर्णायकचर्चाः स्यात्. अजित डोवल चैनीस् प्रतिनिधिभ्यः साकं करिष्यति. ओणपर्वणि जन्माष्टमी आघोषस्य पूर्वसिद्धताया साकम् एर्नाकुलं तिरुमला देवस्थानमन्दिरे बालगोकुलं श्रीकृष्णभगवद्दर्शनं सङ्घाटयत्. शोभयात्रायै बालकृष्णम् ओणवस्त्राणि अधारयत्. जन्माष्टमी आघोषाणाम् अङ्कतया कोच्चि महानगरे नैके कार्यक्रमाः आसूत्रणमकरोत्. अष्टमिरोहिणी आघोषस्य तथा ओणाघोषस्य च भागतया बालगोकुलं कोच्चि महानगरे श्रीकृष्णभगवद्दर्शनम् असङ्घाटयत्. एर्नाकुलं तिरुमला देवस्थस्य पञ्चाब्जपुरेश्वरमन्दिरे आसीत् कार्यक्रमाः अभवत्. बालगोकुलेन आयोजित श्रीकृष्णजयन्ती शोभायात्रायां समानीयन् श्रीकृष्णमूर्तिं पारम्परिक ओणवेषेण अलङ्कुर्वन् पुष्पहारं धारयित्वा आरतिम् आकरोत्. भजनस्य पश्चातले आसीत् अयं कार्यक्रमाः अभवन्. प्रशस्तभजनकलाकारी मेधा अशोक् श्रीकृष्णमूर्तिं स्वीकृतवती. जन्माष्टमी आघोषाणां भागरूपेण विभिन्नकार्यक्रमाः कोच्चि महानगरे आसूत्रितमासीत्. बालगोकुलं कोच्चि महानगरस्य कार्यदर्शि आर् वेणुगोपाल्, राजस्वं जनपदकोषाध्यक्षः GR प्रत्याश् इत्यादयः भागमगृहन्. वार्तादलं जनम्. ओणपर्वणपूजाभ्यः शबरिगिरिमन्दिरं समुद्घाटयति. निमेषाणां परं 5 तन्त्री कण्ठर् ब्रह्मदत्तस्य सान्निध्ये मुख्यार्चकः प्रसाद् ईडी मन्दिरम् उद्घाटनं कृत्वा दीपं प्रज्वालयति. उत्तराषाढदिने प्रातः 5 दर्शनं समारभ्यते. श्रावणदिने अय्यप्पभक्तेभ्यः उद्योगस्थेभ्यः च सग्दिः भविष्यति. वर्षेऽस्मिन् तिरुविदाङ्कूर् देवस्थान समिति श्रावणसग्दिः साक्षात् सञ्चालयति. पूजाकार्याणि पूर्तीकृत्य ऑगस्ट 28 दिनाङ्के 10 मन्दिरं कीलयति. ओणपर्वणः स्वागतीकरणाय सिद्धानि सन्ति मातोरि विग्रहाणि. पालक्काड पल्लशनायाम् अधिवसन् कुम्भारसामाजिकाः मृत्तिकारूपाणि इमानि निर्माणं कुर्वन्ति. प्रतिगृहं सञ्चरणं कृत्वा कुम्भागारं मातोरि विग्रहाणां विक्रयणं कुर्वन्ति. कण्णन्नूर् पाडं कुम्भारसामाजिकानां भवनेषु मृत्तुमाधोरिरूपाणि विक्रयाय सिद्धानि सन्ति. पालक्काड् जनपदस्य ओणाघोषे प्रधानं भवति मृत्तिकाविग्रहाणि इमानि. पूर्वकालेषु जनाः गृहेषु एव मृद्रूपाणां निर्माणं कुर्वन्ति स्म. पङ्गेन माधोरि निर्माणं करोति. ब्रह्मविष्णुमहेश्वराः परिचारकाः च रूपेषु सङ्कल्पयति. उत्तराषाढ श्रवणनक्षत्रदिनेषु गृहाणाम् अङ्गणे विधानिकां संस्थाप्य महाबलिं पूजयति. मृत्पात्राणि निर्माणं कृत्वा उपजीवनं कुर्वन् कुम्भाराणां प्रधानधनार्जनमार्गं भवति ओणपर्वणि माधोरि विक्रयम्.
വാർത്താദളം ജനം. വാർത്താ സംസ്കൃതമത്ര സമ്പദ്യത്തെ സർവേഭ്യോ വാർത്താ സംസ്കൃത പ്രേക്ഷകേഭ്യോ ജനം ദൃശ്യവാഹിന്യാः ഓണാശംസാः. അഗ്രിമവാർത്താ സംസ്കൃതം ശനിവാസരെ സായം 5:15 अधिकवार्तानां दृश्यानां कृते जनं tv.com सन्दृश्यतां. शुभं भूयात्.